ओमथ श्री शनैश्वर कवचस्तोत्रम् अथ विनियोगः। ओम अस्य श्री शनैश्वर कवचस्तोत्र मंत्रस्य तस्य परिशिः अनुष्टुप् छन्दः शनैश्वरो देवता श्रीं शक्तिः सुङ्कीलकं शनैश्वर प्रीत्यर्थे पाठे विनियोगः। नीलाम्बरो नीलवपुः किरीटी गृधस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। शृणुध्वमृतयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरैरिदमनुत्तमं कवचं दैवतावासं व्रजपञ्जरसंज्ञकम् शनैश्वरप्रीतिकरं सर्वसौभाग्यदायकं। श्रीशनैश्वरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु कर्णौ यमानुजः स्यात् नासां वैवस्वतः पातु मुखं मे भास्करः सदा सिग्धकण्ठस्य मे कण्ठं भुजौ पातु महाभुजः कन्दौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा उरुममान्तकः पातु यमो ज्ञानो युगं तथा पदौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षन् मे सूर्यनन्दनः। एते तत्कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवन्ति सूर्यजः। व्ययजन्म द्वितीयस्तु मृत्युस्थानागतोऽपि वा कलत्रस्तु गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। एते तत्कवचं दिव्यं सौरैर्यनिर्मितं पुरा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः।